गजाननं भूतगणादिसेवितं कपिस्तजम्बोफलसारभक्षितम् उमासुतं शोकविनाशकारणं नमामि विघ्नेश्वर पादपङ्कजं। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमः। तस्मै श्री गुरवे नमः।
कुण्डलाढ्य बन्दूकपुष्पं सदृशानन पाणिपादाम् उद्यद्दिनेश किरणारुणदेहं बालं रक्तेश्वरी भजितनिमां शूलकपालहस्तां वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरु कृष्णाय वासुदेवाय देवकीनन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः मृत्युञ्जयाय रुद्राय नीलकण्ठाय शम्भवे अमृतेशाय शर्वाय महादेवाय ते नमः ॐ नमः सूर्याय चन्द्राय मङ्गलबुधाय च गुरुशुक्रशनिभ्यश्च राहवे केतवे नमः कराग्रे वसते लक्ष्मी करमध्ये सरस्वती करमूले स्थिते गौरी प्रभाते करदर्शनम् समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु शुभं करोति कल्याणं आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपं ज्योति नमोऽस्तुते अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा अकाल मृत्युहरणं महाव्याधिनिवारणं सकलदुरितोपशमनं विष्णुपादोदकं पालम् रामं स्कन्दं हनुमन्तं वैनतेयामृतोधरं शयने स्मरे नित्यं दुःस्वप्नं तस्य नश्यते ಕೇಳುವ ಕುಳಿತು ಮಲಗಿ ಪರಮಾದರದಿ ಪಾಡಲು ಕುಳಿತು ಕೇಳುವ ಕುಳಿತು ಕೇಳುವ ಕುಳಿತು ಪಾಡಲು ನಿಲ್ಲುವ ನಿಲ್ಲುವ ಕುಳಿತು ಪಾಡಲು ನಿಲ್ಲುವ
ನಿಂತರೆ ನಲಿವ ನಿಂತರೆ ನಲಿವ ನಲಿದರೆ ಒಲಿವೆನ ನಿಮಗೆಂಬ ಆ ಆ गणपति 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 पालय मां